वल्लभेश हृदयस्तोत्रम् श्रीदेवी उवाच वल्लभेशस्य हृदयं कृपया ब्रूहि शङ्कर। श्रीशिव उवाच ऋष्यादिकं मूलमन्त्रवदेवं परिकीर्तितम्। ॐ विघ्नेशः पूर्वतः पातु गणनाथस्तु दक्षिणे पश्चिमे गजवक्त्रस्तु उत्तरे विघ्ननाशनः आग्नेयं पितृभक्तस्तु नैऋत्यां स्कन्दपूर्वजः वायव्यामाकुवाहस्तु ईशान्यां देवपूजितः ऊर्ध्वः पातु सुमुखो ह्यद्यरायां गजाननः एवं दशदिशो रक्षेत् विकटः पापनाशनः शिखायां कपिलः पातु मूर्धान्याकाशरूपदृक् किरीटः पातु नः फालं भ्रुवोर्मध्ये विनायकः चक्षुषी मे त्रिनयनः श्रवणो गजकर्णकः कपोलयोर्मदनिधिः कर्णमूले मदोत्कटः सदन्तो दन्तमध्ये व्यात्वक्त्रं पातु हरात्मजः चिबुके नासिके चैव पातु मां पुष्करेक्षणः उत्तरोष्ठो जगद्व्यापी त्वद्वरोष्ठो मृतपदः जिह्नां विद्यानिधिः पातु तुल्यान्या पत्सहायकः किन्नरैः पूजितः कण्ठं स्कन्दो पातु दिशांपतिः चतुर्भुजो भुजो पातु बाहुमूले मरप्रियः अंसयोरम्बिकासूनुरङ्गुलीश्च हरिप्रियः आन्त्रं पातु स्वतन्त्रो मे मनः प्रह्लादकारकः प्राणापानौ तथा व्यानमुदां च समानकं यशो लक्ष्मीं च कीर्तिं च पातु नः कमलापतिः हृदयं तु परं ब्रह्मस्वरूपो जगतिपतिः स्तनौ तु पातु विष्णुर्मे स्तनमध्यं तु शाङ्करः उदरं तुन्दिलं पातु नाभिं पातु सुनाभिकः कटिं पात्वमलो नित्यं पातु मध्यं तु पावनः मेढ्रं पातु महायोगी तत्पार्श्वं सर्वरक्षकः गृहाग्रजः पातु अणुं पातु जितेन्द्रियः शुक्लं पातु सुशुक्लस्तु उरु पातु सुखप्रदः जङ्गदेशे ह्यस्वजङ्गो जानुमध्ये जगद्गुरुः गुल्फौ रक्षाकरः पातु पादौ मे नर्तनप्रियः सर्वाङ्गं सर्वसन्धौ च पातु देवारिमर्दनः पुत्रमित्रकलत्रादीन् पातु पाशाङ्कुशाधिपः धनधान्यपशुंश्चैव गृहं चैत्रं निरन्तरं पातु विश्वात्मको देवो वरदो भक्तवत्सलः रक्षाहीनं तु यत्स्थानं कवचेन विना कृतं तत्सर्वं रक्षयेद्देवो मार्गवासी जितेन्द्रियः अटव्यां पर्वताग्रे वा मार्गे मानावमानगे जलस्थलगतो वापि पातु मायापहारकः सर्वत्र पातु देवेश सप्तलोकैकसंक्षितः य इदं कवचं पुण्यं पवित्रं पापनाशनं प्रातःकाले जपेन्मर्त्यः सदा भयविनाशनं कुक्षिरोगप्रशमनं लूतास्फोटनिवारणं मूत्रकृच्चप्रशमनं बहुमूत्रनिवारणं बालग्राहादिरोणानाशनं सर्वकामदं यः पठेद्वारयेद्वापि करस्तास्य यत्र यत्र गतश्चास्पि तत्र तत्रार्थसिद्धिदम् यः शृणोति पठति द्विजोत्तमो विघ्नराजकवचं दिने दिने पुत्रपौत्रसुकलत्र सम्पदः कामभोगमखिलांश्च विन्दति यो ब्रह्मचारिण अचिन्त्यमनेकरूपं ध्यायेज्जगत्त्रयहिते रतमापध्वनं सर्वार्थसिद्धिं लभते मनुष्यो विघ्नेश सायुज्यमुपेन्न संशयः।